ओम मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तमे पाठे तत्र आदौ अस्माभिः तथा युक्तं चानीप्सितम् इति सूत्रगतः विचारः कृतः। यद्यपि विगतपाठे एव अत्र उदाहरणद्वयं दृष्टं, गतपाठे तु तत्र धातूपस्थाप्य फलशालिकर्म इति एतावदेव सूत्रं भवतु इति पूर्वपक्षिणा यदुक्तं तस्य खण्डनं विधाय तथा नास्ति, पृथक् सूत्रद्वयस्य अपेक्षा वर्तते। तत्र तमग्रहणस्यापि वारणार्थानाम् ईप्सितः इत्यादिषु अपेक्ष्यत्वात् तत्र एकमेव सूत्रं द्वयोः अपि न कर्तुं शक्यते, भिन्नानि भिन्नानि प्रयोजनानि सन्ति तत्र। तदनन्तरम् अकथितञ्च इति सूत्रम् अस्माभिः आरब्धम्। अस्य विशिष्टः कश्चन अर्थः तत्र दृष्टः। अपादानादिविशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात् इति सूत्रस्य अर्थः दृष्टः। तर्हि तत्र यद्यपि व्याख्यायां तु अस्माभिः तत्र विशेषेण पूर्वपक्षोपस्थापनपूर्वकं विमर्शः कृतः, परन्तु तत्र अकथितञ्च इति या एषा व्यवस्था, सा व्यवस्था परिगणितानां धातूनां योगे सति एव भवति। सर्वदा नटात् शृणोति इत्यादिषु नटस्य अपादानभूतस्यापि कर्मत्वं न भवति, तत्र षष्ठी एव भवति। यतोहि ये परिगणिताः धातवः सन्ति तेषु षृ इति धातुः नास्ति, न भवति। अतः सार्वत्रिकी एषा व्यवस्था नास्ति। तदर्थं भाष्यस्वारस्यं पुरस्कृत्य भाष्ये दुहियाचि रुधिपृच्छि इत्यादिरूपेण या कारिका पठिता अथवा यत् श्लोकवार्तिकं पठितं तच्छ्लोकवार्तिकं प्रकृते तस्य भावः स्वरचिते पद्ये निवेशितः भट्टोजिदीक्षितेन। तत्र दुह्याच् पचदण्डरुधिप्रच्छिचिब्रूषासु चिमथमुषां कर्मयुगस्यादकथितञ्च अकथितं तथा स्यान्नि हृकृषवः इति तत्र कारिका पठिता। ततः तत्र मूले एव कारिकायाः अर्थः उक्तः। दुह्यादीनां द्वादशानां तथा नीप्रभृतीनां चतुर्णां कर्मणा यद्युज्यते तदेव अकथितं कर्म इति परिगणनं कर्तव्यम् इत्यर्थः। तत्र गान्धोग्धिपयः इति एकम् उदाहरणम् अस्माभिः दृष्टं। ततः व्याख्यायां काश्चन चर्चाः तत्र उद्ग्रन्थस्थविचारानादाय या क्रियमाणा अस्ति तां चर्चां वयम् अत्र पठन्तः स्मः। तत्र
ग्रन्थे नाम व्याख्याग्रन्थे तत्र प्रौढमनोरमा मतं पुरस्कृत्य गोसम्बन्धी पयः कर्मकं दोहनम् इति भवति इत्युक्तं, परन्तु वस्तुतः तत्र नाम इदं यत् कर्म वर्तते तत् कर्म सम्बन्धित्वेन एव गोः बोधं कारयति। एवं खलु तत्र इदमेव तत्र प्रतिपाद्यमानमासीत्। तत्र वस्तुतस्तु इत्यतः पुनः व्याख्यायाः पङ्क्तीः पठामः गतपाठे याः अस्माभिः पठिताः। वस्तुतस्तु अपादानत्वादिविशेषरूपेण अविवक्षितं किन्तु कर्मत्वेन एव विवक्षितम् अकथितम् इति। नाम कर्मत्वेन एव विवक्षितं वर्तते, शेषसम्बन्धित्वेन न विवक्षितं वर्तते इति तत्र प्रतिपाद्यमानमस्ति। तादृशम् अपादानादि कर्मसंज्ञकं स्यात् इत्यर्थः। कारकत्वव्याप्यसंज्ञानां स्वबोधे कर्मत्वादिशक्तिमत्वबोधकत्वात् बोधोऽपि तथैव। एवञ्च गान्दोग्धिपय इत्यत्र गोकर्मकं पयः कर्मकं च दोहनम् इत्येव बोधः। अवधेः सकाशात् द्रवद्रव्यविभागो हि क्षरणं तच्च गोपनिष्ठव्यापारप्रयोज्यम्। एवञ्च कर्तृव्यापारप्रयोज्य विभागविशेषाश्रयत्वात् गोः पयसश्च पूर्वसूत्राभ्यां कर्मत्वम् अस्त्येव। अतएव उभयकर्मकबोधः एव युक्तः न तु सम्बन्धित्वेन गोर्बोधः। एवं खलु उभयकर्मकबोधः एव अत्र वर्तते। अतएव प्रकृतसूत्रभाष्ये अकथितम् इत्यनेन एव सिद्धत्वात् पूर्वसूत्रद्वयस्य वैयर्थ्यमाशङ्क्य ईप्सितमात्रस्य अपि अनेन कर्मसंज्ञायां वारणार्थानाम् ईप्सितः इत्यस्य अनवकाशतया अग्नेर्माणकं वारयति इत्यत्र माणवकस्य अपि अपादानसंज्ञायां प्राप्तायां कर्तृईप्सितं कर्म इत्यारब्धव्यम् इति केचन विचाराः तत्र गतसूत्रद्वयमपि आदाय क्रियमाणाः वर्तन्ते। अपि च सम्बन्धित्वेन अत्र अपादानादीनां कर्म न अपादानादीन् विहाय कर्म न विवक्ष्यते, परन्तु कर्मत्वेन एव कर्म विवक्ष्यते इति तत्र सिद्धान्तः उद्ग्रन्थस्थः अपि अत्र उक्तः वर्तते। यद्यपि सर्वे प्रौढाः इति विषयाः, तथापि पुरतः चर्च्यमानाः वर्तन्ते व्याख्यात्र इति कृत्वा शृणुमः तावदेव। इतः अग्रे अस्माभिः पठनीयं वर्तते। एतावत्पर्यन्तम् अस्माभिः गते पाठे तत्र पठितम्। एवञ्च तत्र अयम् अस्माकं क्रमे कारकप्रकरणस्य 7मः पाठः प्रवृत्तः अभूत्। अधुना तावत् प्रकरणस्यास्य अर्थात् कारकप्रकरणस्यास्य अस्माकं क्रमे 8मः पाठः आरब्धो भवति। एवं खलु तत्र कथयति अग्रे ततश्च द्वेक्ष्योपेक्ष्यसङ्ग्रहाय द्वेष्यस्य उपेक्ष्यस्य च तत्र सङ्ग्रहः तस्य उदाहरणानि तथा युक्तं च आनीप्सितम् इत्यत्र दृष्टानि खलु। उपेक्ष्यस्य उदाहरणं दृष्टं तथा युक्तं च आनीप्सितं, द्वेष्यस्य च उदाहरणं दृष्टं विषं भुङ्क्ते इति। द्वेष्योपेक्षसङ्ग्रहाय तथा युक्तं च आनीप्सितम् इति आरब्धव्यमिति समाहितं। नाम एवं रीत्या आरम्भः कर्तव्यः इति समाधानं तत्र कृतं। क्व भाष्ये, यतोहि गतपङ्क्तौ भाष्यमादाय चर्चा अस्ति खलु क्रियमाणा। कथयति एतेन कर्मसंज्ञा सर्वा सिद्धा भवति अकथितेन। नाम अकथितेन इत्यनेन कर्मसंज्ञा सिद्धा भवति इति कथयति। तत्रेप्सितस्य किं स्यादिति प्रयोजनं कर्मसंज्ञायाः। तत्र ईप्सितस्य किं स्यात् प्रयोजनं कर्मसंज्ञायाः इति पृच्छ्यते। एवं खलु नाम ईप्सितस्य कर्मसंज्ञायाः प्रयोजनं किं स्यात्। एतद् नैव एषा कारिका अस्ति, क्षन्तव्यः एकः श्लोकः अस्ति एषः।
एतेन कर्मसंज्ञा सर्वा सिद्धा भवत्यकथितेन तत्रेप्सितस्य किं कारणं प्रयोजनं कर्मसंज्ञायाः। इतोपि पङ्क्तिद्वयम् इतोपि अस्ति। यत्तु कथितं पुरस्ताद् ईप्सितयुक्तं च युक्तं च तस्य सिद्ध्यर्थम् ईप्सितमेव तु यत् स्यात् तस्य भविष्यत्यकथितेन इति श्लोकद्वयेन इति शब्देन्दुशेखरे स्थितं। श्लोकद्वयेन शब्देन्दुशेखरे तत्र अयं विचारः पुरस्कृत्य उक्तः वर्तते। कथयति एतेन कर्म इत्यादि भाष्यार्थस्तु कैयटे उद्योते च स्पष्टः इत्यास्तां तावत्। भाष्ये काचित् पङ्क्तिः अस्ति, एतेन कर्म इत्येवं रीत्या आरब्धः वर्तते। तत्र तस्य भाष्यस्य अर्थः कः वर्तते इति कैयटे नाम कैयटरचितायां पङ्क्तौ व्याख्यायां कैयटरचितायां व्याख्यायाम् अपि च भाष्यप्रदीपोद्योते नाम कैयटे भाष्यप्रदीपोद्योते इति यदि कथयति तर्हि तु कैयटे इति वक्तव्यस्य अपेक्षा नास्ति खलु। भाष्यप्रदीपोद्योते इति एव खलु वक्तव्यं। मानवः यतोहि प्रदीपव्याख्यायाः निर्माता भवति कैयटः, तर्हि एतद् व्याख्यां विहाय अन्यस्मिन् स्थले उक्तवान् स्यात् वा कैयटः किमपि तत् द्रष्टव्यं खलु इति आस्तां तावत्। नाम भवतु एतावता विचारेण अलम् इति। इतोपि अग्रिमाणि अपि उदाहरणानि अत्र द्रष्टव्यानि वर्तन्ते। किञ्च यावान् विचारः एतावता कृतः सः सर्वोपि उद्ग्रन्थस्थः वर्तते। ततः पूर्वम् अनेकाः विषयः अत्र ज्ञेयः भवति, अपि च सिद्धान्तपूर्वकम् अत्र चर्चा कर्तव्या भवति। नाम सर्वमपि यानि सूत्राणि न पठितानि तानि सूत्राणि आदायापि सर्वोपि सिद्धान्तः सूक्ष्मतया अवलोकनीयः भवति इति भावः। एवं तर्हि गान्धोग्धिपयः इति एकम् उदाहरणम् एतावता सिद्धं वर्तते। अग्रिमम् उदाहरणं तत्र इदानीम् अस्माभिः अवलोकनीयं वर्तते। बलिं याचते वसुधाम् इति अस्ति अग्रिमम् उदाहरणं। दुह्याचपचदण्ड् इति अस्ति खलु। दुहधातोः सम्बद्धम् उदाहरणं तु दृष्टम् अस्माभिः गान्धोग्धिपयः इति। अधुना तावत् याच धातोः इदम् उदाहरणं कथयति व्याख्याता। हरिरिति शेषः नाम कः याचते इति तत्र अध्याह्रियते, कर्ता अध्याह्रियते। तत्र बलिः इति नैव हरिः इति कर्ता, अथवा पौराणिके वाङ्मये तत्र वामनावतारः विष्णोः एकः समभूत्, सः अत्र हरिशब्देन विवक्षितः व्याख्यात्रा अथवा तत्र ग्रन्थकारेण। सम्यक् अग्रे कथयति बलिर्नामासुरविशेषः नाम बलिः अर्थात् असुरविशेषः नाम दैत्यः राक्षसः। तत्सर्वं तदेव पौराणिकम् ऐतिह्यं पुरस्कृत्य ज्ञातुं शक्नुमः। कथयति अग्रे मह्यं देहीति प्रार्थना याचेरर्थः। याचधातुः यः वर्तते अत्र तस्य मह्यं देहि नाम मम कृते ददातु, मम कृते देहि इति एतादृशी प्रार्थना अस्य धातोः अर्थः भवति। कथयति दानानुकूलः मह्यं देहि इति शब्दप्रयोगरूपव्यापारः इति यावत् दानजनकः मह्यं देहि इत्येवं रीत्या शब्दप्रयोगरूपः व्यापारः नाम क्रिया इति याचेः अर्थः भवति इति विशिष्टया शैल्या याचधातोः अर्थं कथयति। कः बोधः जायते इति कथयति।
बलिकर्तृकं वसुधः कर्मकं दानं प्रार्थयते इत्यर्थः। तादृशं दानं यस्य कर्ता बलि अस्ति, बलिकर्तृ यस्य, बलिकर्ता यस्य तत् बलिकर्तृकं किं दानं, वसुधः कर्म यस्य तद् वसुधः कर्मकं दानं, यद् वसुधः कर्मकं दानं वर्तते तत् प्रार्थयते। धातुः आत्मनेपदी। अग्रे उच्यते कर्तुः कर्मत्वविवक्षायां द्वितीया इति नव्याः। अत्र कर्ता यः वर्तते तस्य कर्मत्वविवक्षायां द्वितीया भवति इति नव्याः। एवं खलु वस्तुतः अत्र हरिः यः वर्तते सः वर्तते कर्ता, हरिः कर्ता। बलिः यः वर्तते सः वस्तुतः अपादानरूपः, यत् तस्मात् याचना क्रियते। एवं खलु। अतः अपादानस्य अविवक्षायां प्रकृते तस्य कर्मत्वं भवति अकथितञ्च, अतः द्वितीया विभक्तिः भवति। अतः बलिं याचते इति श्रूयते तत्र। तेषां कथयति कर्तुः कर्मत्वविवक्षायां द्वितीया इति नव्याः। नाम कर्ता अत्र कर्तृत्वेन अथवा दानक्रियायाः कर्ता अत्र विवक्षितः बलिः। नाम अस्मिन् वाक्ये तस्य कर्तुः कर्मत्वविवक्षायां द्वितीया भवति इति नव्याः कथयन्ति केचन। कथयति प्रार्थनारूपव्यापारजन्यदाने जनकतया आश्रयत्वात्। एवं प्रार्थनारूपव्यापारजन्यदाने प्रार्थनारूपक्रिया या वर्तते तया जन्यते यद्दानं तस्य दानस्य जनकतया, नाम तस्य दानस्य दानरूपव्यापारस्य दाने जनकता, नाम तस्य दानस्य जनकतया आश्रयः भवति कः, बलिः। कथयति बलिसम्बन्धी यद्वसुधः कर्मकं दानं तत् प्रार्थयते इत्यर्थः इति तु प्राचीनः। बलिसम्बन्धी वसुधः कर्मकं यद्दानं वर्तते तस्य प्रार्थनां करोति इति अर्थः वाक्यस्य भवति इति प्राचीनाः अत्र प्रतिपादयन्ति, काशिकाकृदादयः अथवा तद्व्याख्यातारः। एवं खलु। इतः प्राक्तनपङ्क्तेः स एव अभिप्रायः। नाम कर्तुः कर्म, नाम दानस्य कर्तुः कर्मत्वविवक्षायाम् अत्र द्वितीया भवति इति। यद्यपि सः दानस्य कर्ता अत्र अपादानभूतः, यदि समग्रं वाक्यं पश्यामः मानवः, बलेः सकाशात् वसुधां याचते इति, बलेः वसुधां याचते इति अपादानत्वे इदं वाक्यं स्यात्। अपादानस्य अविवक्षायां तु बलिं वसुधां याचते इति वक्तव्यम्। अकथितञ्च इत्यनेन कर्मत्वम् इति भावः। मानवः अग्रे बलेः याचते, अग्रे अस्ति अविनीतं विनयं याचते इति अग्रे उदाहरणान्तरम् इतोपि उच्यते। कथयति अभ्युपगमप्रार्थना याचेरर्थः। नामत्र याचधातोः अर्थः वर्तते अभ्युपगमप्रार्थना, अभ्युपगम्य प्रार्थना। नाम अविनीतः अस्ति अयम् इति ज्ञातं, तस्मात् विनयं याचते। नाम भोः भवान् विनयवान् भवतु, विनयं प्रकटयतु इति अभ्युपगम्य, नाम इति अवगत्य
याचना क्रियमाणा वर्तते। कथयति यदा कश्चित् बलवान् अविनीतः दुर्बलं कञ्चित् बाधते, एवं खलु, तदा दुर्बलम् अधिकृत्य इदं वाक्यं प्रवृत्तं। मानवः नाम सः दुर्बलः इदं कथयति। दुर्बलः याचते किं विनीतं, कस्मात् अविनीतात् बलवतः। कथयति विनीतकर्मकम् अविनीतकर्मकं विनयकर्मकम् अभ्युपगमं प्रार्थयते इत्यर्थः। क्षन्तव्यः, अविनीतकर्तृकं विनयकर्मकम् अभ्युपगमं प्रार्थयते इत्यर्थः। अत्र अभ्युपगमशब्दस्य नाम अवगमः इति अर्थः न, तत्र प्रार्थनाविशेषः एव, परन्तु साक्षात् तत्र अभ्युपगमशब्देन किं विवक्षितं, तत्र स्वीकारः, प्रतिज्ञा, अनुमतिः इत्यादयः अर्थाः वर्तन्ते अभ्युपगमशब्दस्य। अतः तत्र तदेव नाम अहम् इतः गन्तुं शक्नुयाम वा, अथवा मयि किञ्चित् कृपां करोतु, मम मारणं वा मम काञ्चित् हानिं वा न करोतु इति एतादृशीम् अनुमतिं पृच्छति। अनुमत्यर्थोऽपि अत्र अभ्युपगमशब्दस्य स्वीकर्तुं शक्यः। कथयति कर्तुः कर्मत्वविवक्षायां द्वितीया इति नवीना, एवं खलु, नाम अत्र याचनायाः कर्ता यः वर्तते तस्य कर्मत्वविवक्षायां द्वितीया विभक्तिः भवति इति उच्यते। कर्तुः कर्मत्वविवक्षायां नैव याचनायाः कर्ता तु भिन्नः, वा न वा? यथा निर्धनः अथवा बलहीनः अविनीतं विनयं याचते, बलहीनः अत्र कर्ता, विनयस्य दाता यः अत्र भवितुम् अर्हति, कः? अविनीतः कर्ता सः, कस्य? विनयरूपिणः दानस्य कर्ता अविनीतः, तस्मिन् तस्य कर्मत्वविवक्षायाम् अत्र द्वितीया विभक्तिः इति। अत्र अपादानत्वेनापि विवक्षा भवितुम् अर्हति, वा न वा? तत्र टीकान्तरेषु तु अपादानत्वेनैव अत्र दृश्यते। कर्मत्वेन विवक्षा तु अस्ति, परन्तु पूर्वं वस्तुतः सः कः? अविनीतः अत्र अपादानरूपः एव। अपादानत्वस्य अविवक्षायां कर्मत्वं भवति इति भावः। अविनीतात् विनयं याचते, यथा बलेः वसुधां याचते इतिवत् अत्रापि तस्य अपादानत्वस्य अविवक्षायां कर्मत्वं भवति, कर्मत्वात् द्वितीया भवति, अकथितं च इति भावः। एवं खलु। अग्रे तत्र तण्डुलान् ओदनं पचति इति दुह्याच् पच धातुः अस्ति खलु अग्रिमः, पचधातोः इदम् उदाहरणं भवति। तत्र कथयति विक्लित्यनुकूलव्यापारः पचैरर्थः, पचधातोः अयमर्थः भवति। तत्र नाम तण्डुलाः करणभूताः अपि भवितुमर्हन्ति। अग्रे यद्यपि व्याख्यातः कथयिष्यति तस्य मतं किम् इति द्रष्टव्यम्।
तण्डुलैः ओदनं पचति इति वस्तुतः अत्र तण्डुलानां कारणत्वम् एवं खलु तद् अविवक्षितम् अतः अकथितञ्च इत्यनेन सूत्रेण तस्य कर्मत्वं भवति अतः तण्डुलान् ओदनं पचति इति तत्र उदाहरणं सङ्गतं भवति एवं खलु आम् तर्हि तत्र अधुना व्याख्याता किं कथयति तत् पश्यामः आदौ तावत् कथयति विक्लित्यनुकूलव्यापारः पचेरर्थः सम्यक् अग्रे कथयति तप्तोदकप्रस्वेदनजनित प्रशिथिल अवयवकत्वात्मकं मृदुविषदत्वं विक्लित्तिः इति पूर्वमपि पठितम् अस्माभिः तण्डुलान् पचति इत्यादौ एवं खलु नाम कर्मणि द्वितीया इत्यादौ कथयति कर्मणि द्वितीया कर्तुरीप्सितं कर्म इत्यस्यापि उदाहरणत्वेन पूर्वं चर्चितं तत्र विक्लित्तिः नाम का इति तत्र यद् लक्षणमुक्तं तत् साक्षात् व्याख्यात्र अत्र उच्यमानं वर्तते नाम तत्र व्याख्यायां यत् लक्षणं विक्लित्तेः उक्तं तद् साक्षात् तथैव अत्र वर्तते कथयति तया ओदनाख्यद्रव्यान्तरं तया कया विक्लित्य ओदनाख्यद्रव्यान्तरं प्रकृतिभूतेषु तण्डुलेषु समवेतं निष्पद्यते इति स्थितिः ये तण्डुलाः अधुना सन्ति ते ओदनाः सम्पद्यन्ते इति भावः कथयति तत्र शिथिलावयवसंयोगविशेषात्मिका विक्लित्तिः समवायसम्बन्धेन तण्डुलेषु वर्तते इति नाम एषा विक्लित्तिः या वर्तते स समवायसम्बन्धेन तण्डुलेषु विद्यमाना भवति तेषु एव भवति इति भावः सरलतया कथनीयम् इति कथयति ओदने तु जन्यजनकभावेन वर्तते तण्डुलेषु समवायसम्बन्धेन वर्तते ओदने तु जन्यजनकभावेन वर्तते यतोहि पूर्वं तण्डुलाः भवन्ति पश्चात् ओदनाः जायन्ते कथयति तण्डुलैः प्रकृतिभूतैः ओदनं करोति इत्यर्थः तदेव खलु तण्डुलैः ओदनं करोति ओदनं पचति इति खलु तत्र तृतीया विभक्तिः अस्ति अतः करणत्वम् अत्र अवगन्तव्यम् कथयति अग्रे तण्डुलसमवायिकारणिकां तत्समवेताम् ओदनजनिकां विक्लित्तिं निर्वर्तयति इत्यर्थः इति नाम समवायसम्बन्धेन तिष्ठति तण्डुले या विक्लित्तिः तत्समवेताम् ओदनजनिकां विक्लित्तिं निर्वर्तयति नाम तादृशं विक्लित्तिं निर्वर्तयति सम्पादयति पाकक्रियया इति अर्थः अस्य वाक्यस्य भवति इति विशेषतया कथयन् अस्ति कथयति तत्र व्यापारफलं विक्लित्तिं प्रति जन्यतया आश्रयत्वात् ओदनः प्रधानं कर्म एवं खलु तादृश ओदनजनिकां विक्लित्तिं प्रति समवायित्वेन आधारत्वात् तण्डुलानां गुणकर्मत्वम् इति तद्विवक्षायां द्वितीया आम् एषः करणत्वं न वदन्नस्ति साक्षात् एषः विशेषशैल्या कथयन् अस्ति न तादृश ओदनजनिकां विक्लित्तिम् ओदनं प्रधानकर्म इति यदुक्तं पूर्वस्मिन् वाक्ये ओदनैः जन्यतया विक्लित्तिः तां विक्लित्तिं प्रति समवायित्वेन आधारत्वात् समवायित्वेन आधारभूताः ते तत्र तण्डुलाः भवन्ति विक्लित्तेः आधारभूताः तण्डुलानां गुणकर्मत्वम् इति नाम तण्डुलानां गौणकर्मत्वं भवति तद्विवक्षायां द्वितीया आम् एतद् विशेषेण अर्थं कथयन् अस्ति वस्तुतः तण्डुलाः अत्र करणरूपाः एव एवं खलु अयं तु अर्थः उच्यमानः अस्ति नाम एवं रीत्या अत्र विक्लित्तेः आधारभूतं भवन्तः समवायसम्बन्धं पुरस्कृत्य तण्डुलान् अवगच्छन्तु वस्तुतः अयम् अर्थः भवति परन्तु तत्र सरलतया अवगन्तव्यं चेत्
तण्डुलाः करणरूपाः। यैः तण्डुलैः तत्र पाकक्रिया क्रियते, ओदनं साध्यते। अतः करणत्वस्य अविवक्षायां प्रकृते अकथितं च इत्यनेन सूत्रेण कर्मत्वं भवति। तण्डुलान् पचति। देवदत्तः तण्डुलान् पचति। देवदत्तः तत्र तण्डुलान् ओदनं पचति। पक्षे पाचकः अथवा देवदत्तः अथवा पाचकः देवदत्तः तण्डुलैः ओदनं पचति इत्यपि भवितुम् अर्हति। तण्डुलान् ओदनं पचति उभयतः अपि वाक्यं भवितुम् अर्हति। व्याख्याता कथयति तण्डुलसम्बन्धिनीम् ओदनजनिकां विक्लित्तिं निर्वर्तयति इति तु प्राचीनः। नाम ते एवं रीत्या अस्य अर्थम् अवगच्छन्ति इति भावः। समीचीनम्। दुह्याच् पच। अधुना अग्रे भवति धातुः दण्डधातुः। तस्य उदाहरणं मूले प्रदत्तं वर्तते। गर्गान् शतं दण्डयति। एवं खलु? कथयति दण्डधातुः ग्रहणानुकूलव्यापारार्थकः प्रकृते। गर्गेभ्यः 100 गृह्णाति इति वस्तुतः गर्गाणामत्र अपादानत्वं भवेत्। तस्य अविवक्षा भवति। अविवक्षितत्वात् तत्र अकथितं च इत्यनेन कर्मत्वं भवति गर्गाणाम्। अतः गर्गान् इति द्वितीया श्रूयते। पश्यामः किं कथयति व्याख्यातः। दण्डधातुः ग्रहणानुकूलव्यापारार्थकः। अस्तु अग्रे कथयति ताडनादिना गर्गेभ्यः सुवर्णशतं गृह्णाति इत्यर्थः। एवं पश्यन्तु, गर्गेभ्यः तेषाम् अपादानत्वं वर्तते। कथयति ताडनादिव्यापारप्रयोज्यग्रहणविषयत्वात् 100 प्रधानकर्म। नाम अत्र 100 यद् वर्तते तस्य प्रधानकर्मत्वं वर्तते। गर्गाणां तु तद्ग्रहणावधित्वात् अपादानत्वात् गुणकर्मत्वं, तेषां गुणकर्मत्वं गौणकर्मत्वं भवति इति भावः। कथयति ग्रहणं हि परकीयद्रव्यस्य तत्र कथयति परस्वत्वनिवृत्तिपूर्वं स्वीकरणं। नाम परकीयद्रव्यस्य, द्रव्यं परकीयम् अन्यस्य भवति, परन्तु परस्वत्वनिवृत्तिः नाम परेषां तत्र स्वत्वस्य निवृत्तिः क्रियते। परे इदं मदीयम् इति वक्तुं तदा न प्रभवन्ति। तादृशनिवृत्तिपूर्वकं स्वीकरणं ग्रहणं भवति इत्युच्यते। कथयति तत्र स्वत्वविश्लेषे गर्गाणाम् अवधित्वात् अपादानत्वं ध्रुवमपाये पादानम् इत्यत्र ज्ञास्यते। नाम तेभ्यः विश्लेषः भवति, अपायः भवति 100 इत्येतस्य स्वीकारक्रियया, ग्रहणक्रियया इत्यर्थः। अतः तेषाम् अपादानत्वं वर्तते। कथयति ग्रहणघटक तादृशविश्लेषप्रतियोगिभूतः स्वत्वाश्रयत्वात् कर्मत्वं च। नाम तत्र गर्गाणाम् अवधित्वात् अपादानत्वम् इत्युक्तं खलु। ततः किं कथयति ग्रहणघटकतादृशविश्लेषप्रतियोगिभूत स्वत्वाश्रयत्वात् कर्मत्वं च। कर्मत्वं तु तत्र प्रधानकर्मत्वं तु 100 इत्येतस्य भवति। गौणकर्मत्वं तु एतेषां नाम अविवक्षया कर्मत्वमपि कथयन्नस्ति। नाम अपादानत्वमपि अस्ति, कर्मत्वं चकारेण कर्मत्वमपि अस्ति, परन्तु चकारेण कर्मत्वं कथमस्ति तद् एवं कथयन्नस्ति। तादृशविशेषविश्लेषप्रतियोगिभूतस्वत्व आश्रयत्वात् कर्मत्वं च तेषां वर्तते। एवं खलु।
अग्रे गच्छति। तत्र अपादानत्वम् अनादृत्य कर्मत्वविवक्षायां द्वितीया। एवं खलु। गर्गसम्बन्धिकमिति तु प्राञ्चः। तेषां मते अत्र अर्थबोधः अर्थबोधे नाम शाब्दबोधे तत्र सम्बन्धः प्रकट्यते तैः इति भावः। एवं खलु। तदेव व्याख्यात्रापङ्क्तिद्वयेन इतः प्राक्तनपङ्क्तिद्वयेन अपादानत्वमपि प्रतिपादितं वर्तते, कर्मत्वमपि प्रतिपादितं वर्तते। कर्मत्वस्य कथनं तस्य चिन्तनीयम्। उद्ग्रन्थेषु कथं तत् इतोपि प्रतिपादितम् अस्ति अथवा प्रकृते यदुक्तं किं ग्रहणघटकतादृशविश्लेष ग्रहणे घटयति तादृशविश्लेषः नाम अपादानत्वम् अपायः विश्लेषः नाम अपायः तत्प्रतियोगिभूत नाम तस्य प्रतियोगिभूतः भवति स्वत्वाश्रयत्वात् स्वत्वस्य आश्रयत्वं कर्मत्वञ्च इति कथयन्नस्ति। अतः एषा पङ्क्तिः चिन्तनीया इतोपि भवतु न। आं तर्हि किम् उक्तं? तर्हि अत्र एतां प्रौढव्याख्याम् अपि श्रुतवन्तः वयं, परन्तु इदं तु सामान्येन ज्ञायते, सरलतया च ज्ञायते। गर्गेभ्यः नाम गर्गाः ये वर्तन्ते तेषां सकाशात् अपायः भवति कस्य? शतस्य। अतः अवधिभूताः ते गर्गाः अपादानभूताः वस्तुतः अपादानरूपाः वस्तुतः। तेषाम् अपादानत्वेन अविवक्षा नाम विवक्षा न क्रियते, तदा अकथितं च इत्यनेन तेषां कर्मत्वं भवति, तावदेव। एवं खलु। तदनन्तरं अग्रे दुह्याचपचदण्ड रुध इति खलु धातुः अस्ति, तस्य उदाहरणमुच्यते। व्रजम् अवरुणद्धिगाम् इति इत्यस्ति। अत्र कृष्णः कर्तृत्वेन अध्याहार्यः। एवं खलु। व्रजं वस्तुतः अत्र अधिकरणरूपं। व्रजे गाम् अवरुणद्धि। अतः प्रकृते अधिकरणत्वस्य अविवक्षायां व्याख्यां पश्चात् पश्यामः। अदौ सामान्यतया सरलतया च उदाहरणस्य अर्थम् अवगच्छामः। गवाम् अवरोधः क्रियते अथवा गोः अवरोधः क्रियते कृष्णेन अथवा केनापि गोपेन। अवरोधः कुतः? नाम अग्रे न गच्छतु भवती, अत्रैव तिष्ठतु, अहं भवत्याः अलङ्करणं करोमि अथवा स्नापयामि, भोजयामि, किमपि कस्मिंश्चिदपि प्रसङ्गे। तत् स्थानं किं यत्र इदं सर्वं जायमानम् अस्ति इति चेत् तत् स्थानं भवति व्रजम्। एवं खलु। श्रीकृष्णस्य कर्मभूमिः, प्रसिद्धग्रामविशेषः। तत्र गाम् अवरुणद्धि वनः। तत्र व्रजम् अधिकरणत्वस्य अविवक्षा जायते प्रयोक्तुः। अतः अविवक्षितत्वात् तस्य कर्मत्वं भवति। अतः व्रजम् इति कर्मणि द्वितीया श्रूयते। गाम् अत्र प्रधानं कर्म भवति, व्रजं गौणकर्म भवति इति भेदः। तच्च पूर्वमपि उक्तमेव। गौणं कर्म तदेव यत्र अकथितञ्च इत्यनेन कर्मत्वं विहितं भवति।
एवं खलु कर्तुरीप्सितं कर्म तथा युक्तं च अनीप्सितम् इति वा तद्विहितं कर्मत्वं तु कर्मत्वं भवति। व्याख्याता किं कथयति अधुना पश्यामः। कथयति निर्गमप्रतिबन्धपूर्वक यत्किञ्चित् स्थित्यनुकूलबन्धनद्वारकपिधानादिव्यापारो रुधेरर्थः। रुधधातोः अर्थं विशिष्ट्या शैल्या कथयन् अस्ति। निर्गमनप्रतिबन्धः नाम निर्गमनस्य प्रतिबन्धो न भवतु, अत्रैव स्थातव्यं, दोहनकालो वा अथवा कार्यान्तरं वा इति गोः अवरोधः क्रियते। तत्र रुधधातुः प्रयुज्यते। अवरुणद्धि इत्यत्र अवोपसर्गपूर्वकः तत्र रुधधातोः तौदादिकं क्रियापदमिदं भवति अवरुणद्धि इति। लट्लकारे प्रथमपुरुषस्य एकवचने अवरोधं करोति इत्यर्थः, अवरोधयति इत्यर्थः। कथयति प्रतिबन्धपूर्वकतया यत्किञ्चित् चिरस्थित्यनुकूल नाम यत्किञ्चित् अधिकरणक एवं खलु, नाम तत्र व्रजादि अधिकरणरूपाः भवन्ति खलु, तत्रैव चिरस्थित्यनुकूल नाम चिरस्थितिजनक नाम चिरस्थितिः तत्रैव भवतु, इतः अग्रे न गन्तव्यम् अथवा अन्यत्र न गन्तव्यं। बन्धनादिव्यापारः नाम द्वारादीनां बन्धनं कृत्वा सर्वम् अथवा नाम बन्धनं कृत्वा तत्र द्वारस्य पिधानं क्रियते, तादृशव्यापारः नाम तादृशी क्रिया रुधधातोः अर्थः भवति। नाम अवरोधविशेषः एव विशिष्ट्या शैल्या कथितः अस्ति। अत्र भीतेः अपेक्षा नास्ति। नाम एतादृशं जटिलं वाक्यं दृष्ट्वा तावदेव विवक्षितम् अत्र, नाम कथञ्चित् गौः ततः न गच्छेत्, तत्रैव स्थितः भवतु इति, तावदेव सरलतया भाषया इति कथयामः। अस्तु, अग्रे कथयति गां निर्गमप्रतिबन्धपूर्वकं व्रजे चिरस्थितिकां करोति इत्यर्थः। तदेव निर्गमनं न भवतु भवत्याः अथवा गोः निर्गमनं न भवतु, अत्रैव चिरस्थितिः भवतु, अतः तादृशचिरस्थितिकां तां गां करोति इति भावः। कथयति अत्र चिरस्थितिं प्रति व्रजस्य अधिकरणत्वम् उपेक्ष्य, तदेव व्रजम् अधिकरणरूपं वर्तते, तदुपेक्ष्य गोद्वारा तत् स्थित्याश्रयतया कर्मत्वविवक्षायां द्वितीया। नाम तदेव अधिकरणत्वम् तत्र अविवक्ष्यते एव क्षन्तव्यः। अधिकरणत्वं तत्र यद्वर्तते तस्य विवक्षा न क्रियते, अविवक्षितं भवति। अतः तत्स्थाने कर्मत्वं प्राप्नोति तदधिकरणम्। अतः व्रजं नाम कर्मणि द्वितीया भवति इति भावः। कथयति अग्रे व्रजसम्बन्धिनं गोकर्मकं चिरस्थित्यनुकूलव्यापारं करोति इति प्राचीनाः नाम प्राचीनानां मते एवम् अर्थः अत्र अवगतो भवति इति बोधः तैः उच्यते इति भावः। एवं खलु। एवं तर्हि दुह्याच पाच दण्डरुध प्रच्छ अस्ति, प्रच्छज्ञीप्सायाम् इति अग्रिमः धातुः अत्र भवति। तत्र उदाह्रियते माणवकं पन्थानं पृच्छति, मूले पश्यन्तु। एवं किल अत्र माणवकः अपि अपादानभूतः भवितुम् अर्हति। इत्यस्ति। नाम वस्तुतः माणवकात् पन्थानं पृच्छति, नाम पृच्छ
क्रिया अत्र वर्तते, परन्तु पथः विषये यस्य सकाशात् ज्ञातव्यं वर्तते सः माणवकः। एवं खलु? अतः कथयति व्याख्याता तु अग्रे विशेषशैल्या कथयति, परन्तु आदौ तदेव माणवकस्य अत्र अपादानत्वं भवति। वस्तुतः माणवकात् पन्थानं पृच्छति इति तत्र भवेत्, परन्तु अपादानत्वस्य अविवक्षायाम् अकथितञ्च इत्यनेन माणवकस्य कर्मत्वं भवति, कर्मत्वात् द्वितीया। अतः माणवकं पन्थानं पृच्छति। पन्थाः अत्र प्रधानं कर्म भवति, माणवकः च अत्र गौणकर्म सम्पद्यते। समीचीनम्। अग्रे कथयति जिज्ञासितव्यार्थज्ञानानुकूलः केन पथा गन्तव्यम् इति अभिलापादिरूपव्यापारः, अभिलाप इत्येव स्यात् इति चिन्तयामि, अभिलाषा इति तु न स्यात्, अभिलापादिरूपव्यापारः पृच्छतेरर्थः नाम पृच्छधातोः अयमर्थः वर्तते इति भावः। नाम जिज्ञासितव्यः वर्तते, नाम जिज्ञासा कर्तव्या वर्तते यस्य अर्थस्य, तादृश अर्थज्ञानानुकूलः, नाम तादृश अर्थज्ञानजनकः केन पथा गन्तव्यम् इति अभिलापादिरूपव्यापारः, नाम एतादृश अभिलापः, संलापः, वार्तालापो वा एतादृशव्यापारः नाम क्रिया पृच्छधातोः अर्थः भवति प्रकृतसन्दर्भे पथः विषये पृच्छमानं वर्तते। अन्यस्मिन् सन्दर्भे यं विषयमादाय प्रश्नः क्रियते सः विषयः तत्र आगत्य युक्तः भवति, तत्तदादाय पृच्छधातोः अर्थः अवगन्तुं शक्यः। एवं खलु? ततः कथयति तत्र विषयतया ज्ञानरूपफलाश्रयत्वात् पन्थाः प्रधानकर्म। एवं खलु? ज्ञानरूपफलाश्रयभूतः पन्थाः प्रधानकर्म भवति। कथयति तज्ज्ञानं प्रति जनकतया आश्रयत्वात् माणवको गौणकर्मत्वं तस्य माणवकस्य भवति। कथयति माणवकेन पन्थानं ज्ञातुमिच्छति इत्यर्थः। आम्, एतेन करणत्वं विवक्षितं वर्तते, न कारणत्वम् अविवक्षितम् अस्ति इति उच्यते। केन? व्याख्यात्रा। तद् विवक्षाधीनं भवति, तस्य अपादानत्वमपि भवति, विवक्षातः कारकाणि भवन्ति। एतेन करणत्वेन विवक्षा कृता, करणत्वेन माणवकः स्वीकृतः वर्तते खलु? कथयति माणवकेन पन्थानं ज्ञातुमिच्छति। अग्रे कथयति अत्र माणवके करणत्वविवक्षायां द्वितीया, करणत्वविवक्षायाम् इति न, करणत्व अविवक्षायां, नाम करणत्वं वा अपादानरूपं वा करणत्वेन वा अपादानत्वेन वा माणवकः अत्र वस्तुतः वर्तते, तथा करणत्वेन अविवक्षा क्रियते अथवा अपादानत्वेन अविवक्षा क्रियते। अविवक्षायां जातायां तस्य कर्मत्वं सम्पद्यते, तत्र च अकथितञ्च इत्युच्यते। अतः माणवकं पन्थानं पृच्छति, देवदत्तः माणवकं पन्थानं पृच्छति इति वक्तुं शक्नुमः, अथवा देवदत्तः माणवकेन पन्थानं पृच्छति अथवा देवदत्तः माणवकात् पन्थानं पृच्छति इत्यपि वक्तुं शक्नुमः। अकथितञ्च इत्यस्य तु उदाहरणं देवदत्तः माणवकं पन्थानं पृच्छति इति भवेत्, यतोहि पृच्छधातुना अत्र योगः वर्तते, स च परिगणितेषु धातुषु द्विकर्मकेषु अन्तर्भवति। व्याख्याता अग्रे कथयति पथिविषयकं माणवकसम्बन्धिज्ञानमिच्छति इत्यर्थः इति प्राञ्चः। अयमर्थः वस्तुतः अत्र ज्ञातव्यः इति प्राञ्चः नाम प्राचीनाः कथयन्ति। एवं खलु?
अग्रे कथयति वृक्षम् अवचिनोति फलानि इति। अत्र अपि वृक्षः अपादानभूतः, अवचयनं करोति। कस्मात्? वृक्षात्। वृक्षात् अवचिनोति फलानि। अत्र तदेव सरलतया कथयामि चेत् वृक्षः अपादानभूतः, तत्र अपादानत्वम् अविवक्षितम् इति कृत्वा तत्र फलानि यानि वर्तन्ते, क्षन्तव्यः, अपादानभूतः वृक्षः, तस्य अपादानत्वेन अविवक्षा कृता इति कृत्वा तत्र कर्मत्वं भवति अकथितञ्च इत्यनेन इति भावः। सम्यक् कथयति वृक्षात् प्रच्याव्यफलान्यादत्तीत्यर्थः। एवं खलु? वृक्षात् पृथक् कृत्य फलानि प्रच्याव्य अर्थात् पृथक् कृत्वा फलानि आदत्ते, नाम स्वीकरोति, गृह्णाति इति अर्थः भवति। कथयति प्रच्याव्य आदान अनुकूलः व्यापारः। एवं खलु? प्रहारादिरूपः अथवा हस्तेन निष्कासयति अथवा हस्तेन गृहीतुं न शक्यन्ते, तर्हि लोष्टेन प्रहारं कृत्वा, लोष्टेन दण्डविशेषेण प्रहारं कृत्वा अथवा मृत्खण्डविशेषेण प्रहारं कृत्वा तत्र फलानि अवचिनोति। कथयति लोष्टप्रहारादिरूपः अवपूर्वकचिञ्धातोरर्थः। तदेव पृथक्करणम् इति चिञ्धातोः अर्थः इति भावः। कथयति तत्र प्रच्याव्यादानविषयत्वात् फलानि प्रधानकर्म, फलानि अत्र प्रधानकर्मरूपाणि वर्तन्ते। प्रच्यव अवधित्वात् वृक्षः अपादानं, तदेव नाम यस्मात् पार्थक्यं क्रियमाणं वर्तते सः वृक्षः तु अत्र अपादानरूपः वर्तते इति भावः। अतः तदेव कथयति तस्य अपादानत्वम् उपेक्ष्य कर्मत्वविवक्षायां द्वितीयः। एवं खलु? द्वितीयः भवति। कथयति वृक्षस्य प्रच्यव आश्रयत्वेन, नाम प्रच्यवं यद् वर्तते तस्य आश्रयत्वेन वृक्षस्य कर्मत्वात्, कथयति कर्मत्वात् प्रच्यवस्य विभागस्य द्विनिष्ठत्वात्। नाम किं कथयति पश्यन्तु। आदौ तु उक्तवान् तस्य अपादानत्वम् उपेक्ष्य कर्मत्वविवक्षायां द्वितीया भवति इत्युच्यते। सम्यक्। अग्रे वृक्षस्य फलप्रच्यवाश्रयत्वेन, नाम वृक्षः यः वर्तते सः फलानां प्रच्यवक्रियाया वर्तते, नाम पृथक्करणक्रियाया वर्तते, तस्य आश्रयत्वेन कर्मत्वम् अस्ति तस्य, कस्य? वृक्षस्य। प्रच्यवस्य विभागस्य कर्मत्वात् प्रच्यवस्य विभागस्य, नाम प्रच्यवस्य विभागः यः वर्तते इति द्विनिष्ठत्वात्, नाम तस्य कर्मत्वमपि वर्तते अपादानत्वमपि वर्तते। नाम प्रच्यवस्य विभागस्यापि आश्रयः वृक्षः, फलप्रच्यव आश्रयत्वम् अपि वृक्षः इति कृत्वा तस्य कर्मत्वमपि वर्तते इति कथयन् अस्ति एषः। विशिष्टाभिप्रायज्ञानाय तु एकवारम् उद्ग्रन्थोऽपि द्रष्टव्यः। अस्तु, अग्रे कथयति वृक्षसम्बन्धी यत् प्रच्युतफलादानं तत् करोति इति प्राचीनः। इति प्राचीनः अत्र एवं रीत्या सम्बन्धविशेषं पुरस्कृत्य अर्थम् अवगच्छन्ति अथवा बोधं कथयन्ति इति भावः। एवं खलु? एवं तर्हि दुह्या च पचदण्ड रुधप्रच्छचि, इदानीम् अग्रे वर्तते धातुः ब्रू इति।
तत्र उदाह्रियते। माणवकं धर्मं ब्रूते शास्ति वेति व्याख्याता कथयति। मूले अस्ति खलु। माणवकं धर्मं ब्रूते शास्ति। ब्रूधातोः शास्धातोः च युगपदेव उदाहरणमिदम् उक्तम्। एकेन एव वाक्येन इदम् उदाहरणम् उक्तवान् ग्रन्थकारः। एवं खलु कथयति। बोधनानुकूलव्यापारः। अस्तु, आदौ सामान्य सरलतया कथय। माणवकं धर्मं ब्रूते शास्ति वा इत्यस्ति खलु। अत्र माणवकः यः वर्तते सः वस्तुतः नाम सम्प्रदानभूतः भवेत् खलु। माणवकाय धर्मं ब्रूते, माणवकाय अनुशासनं ब्रूते। ब्रूते अर्थात् कथयति, वदति। शास्ति अर्थात् तदेव अनुशासनं करोति, नाम तदेव कथयति, उपदेशविशेषं करोति इत्येव अर्थः। तत्र माणवकस्य सम्प्रदानत्वस्य माणवके सम्प्रदानत्वस्य अविवक्षया अकथितं चैत्यनेन कर्मत्वात् द्वितीया उच्यते। अतः माणवकं धर्मं ब्रूते इति वा माणवकं धर्मं शास्ति इति वा वाक्यम् अत्र प्रयोक्तव्यं। माणवकं धर्मं ब्रूते इति यदि कथयामः तर्हि धर्मः तत्र प्रधानं कर्म, माणवकः तत्र गौणकर्म। एवमेव धर्मं शास्ति, माणवकं धर्म एवं माणवकं धर्मं शास्ति इत्यत्रापि तथैव। धर्मः प्रधानं कर्म, माणवकः गौणं कर्म इति सरलतया अवगत्य अधुना पश्यामः व्याख्याता किं कथयति। बोधनानुकूलव्यापारः चोदनालक्षणोऽर्थो धर्मः इत्यादि शब्दप्रयोगात्मको ब्रूयोरर्थः इति। तत्र बोधनानुकूलः व्यापारः नाम ब्रूधातोः अर्थः कः तदेव कथ्यते। बोधनानुकूलः व्यापारः नाम बोधनजनकः व्यापारः नाम क्रियाविशेषः। चोदनालक्षणो धर्मः, मीमांसाशास्त्रे धर्मलक्षणम् उच्यते। चोदना नाम प्रेरणाविशेषः, नाम अस्माकं बुद्धिः सम्प्रेरिता भवतु सर्वदा करणीयेषु कार्येषु एव। एतादृशः चोदनालक्षणः यः अर्थः सः धर्मः भवति इति मीमांसादौ उच्यते। कथयति इत्यादि शब्दप्रयोगात्मकः ब्रूयः अर्थः। नाम एवं रीत्या तस्य कृते शब्दः उच्यते, तत्शब्दस्य प्रयोगः क्रियते माणवकस्य कृते। अतः अत्र ब्रूधातोः अयमर्थः अवगन्तव्यः। ब्रूय व्यक्तायां वाचि नाम कथयति इति भावः। तदेव अग्रे कथयति माणवकाय धर्मं बोधयति इत्यर्थः। माणवकः यः वर्तते तस्य कृते धर्मं बोधयति। कथयति व्यापारप्रयोज्यबोधविषयत्वात् धर्मः प्रधानकर्म। प्रधानकर्म धर्मः भवति, तद् उक्तमेव पूर्वं। कथं भवति तद् कथयन्नस्ति अत्र। अग्रे कथयति बोधविषयेण कर्मणा अभिप्रेयमाणत्वात् माणवकः सम्प्रदानम्। खलु कर्मणा यमभिप्रैति स सम्प्रदानम् इति अग्रे पठिष्यते अस्माभिः। तस्य सम्प्रदानत्वम् उपेक्ष्य धर्मद्वारा बोधाश्रयत्वात् कर्मत्वविवक्षायां द्वितीया इति कथयति। सम्यक्। अतः माणवकम् इत्युच्यते। शास्धातोः विषये अपि अग्रे कथयिष्यति। अत्र च कः अर्थः सम्भवति इत्यपि अग्रे कथयिष्यति। प्राचीनानां मते कः अर्थः भवति इत्यपि कथयिष्यति। तद् अग्रिमे पाठे वयं पठिष्यामः।
अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे एषः अष्टमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।